एतदुक्तं भवति इत्यनेन किमुक्तं क्षेत्रज्ञाः भिन्नभिन्नाः भवन्ति तत्र वैविध्यं प्रदर्शितम् व्यवस्थित धारक पोषक भोग्य विशेषाणाम् इत्यस्ति किल तदपि क्षेत्रज्ञ विशेषणमेव मुक्तानां तादृश विशेषणम् अनावश्यकम् तेषां क्षेत्रज्ञानां मुक्तानां स्वस्य च अविशेषेण अनुभवसम्भवे इत्यस्ति किल अनुभवसम्भवे इत्यस्य मया अनुभवोत्पत्तिः इत्यर्थवर्णनं ह्यः कृतम् अनुभवसम्भवे इत्यस्य अनुभवस्य सम्भावितत्वम् उच्यते अनुभवस्य सम्भावितत्वम् अस्ति अनुभवार्हत्वे सति स्वरूप रूप गुण विभव चेष्टितैः अनवधिकाशे आनंदजननं परम ब्रह्म अस्ति तत् परम ब्रह्म किं करोति स्वस्य स्वरूपेण रूपेण गुणैश्च विभवेण चेष्टितैश्च अनवधिकाशे आनंदं जनयति अनवधिकाशे आनंदः षष्ठ्यर्थे अन्वेति षष्ठ्यन्तानाम् अनवधिकाशे आनंदे अन्वयः षष्ठ्यन्तानाम् अनवधिकाशे आनंदे अन्वयः तादृश आनंदजननं परम ब्रह्म अस्ति इति बोधयदेव वाक्यं प्रयोजनपर्यवसायि इत्युक्तम् प्रवृत्तिनिवृत्ति निष्ठं वाक्यं तु पुरुषार्थान्वयबोधः यावत्पर्यन्तं न भवति तावत्पर्यन्तं प्रयोजनपर्यवसायि न भवति तावत्पर्यन्तं प्रयोजनपर्यवसायि न भवति इति स्वस्य इतनेन वदन्ति इदं वाक्यं श्रुत्वा आनन्दः जायत इति कथनार्थं स्वस्य इतनेन वदन्ति स्वस्य इतनेन परब्रह्मणः इत्यर्थः तथा एवं अविशेषाणां मुक्तानां स्वस्य च अविशेषेण अनुभवसम्भवे व्यवस्थित धारक पोषक भोग्य विशेषाणाम् इत्यस्ति किल तत् मुक्तविशेषणं तु न भवितुम् अर्हति तेषां व्यवस्था नास्ति ते तु स्वतन्त्राः अतः क्षेत्रज्ञानां व्यवस्थित धारक पोषक भोग्य विशेषाणां क्षेत्रज्ञानां मुक्तानां स्वस्य च अविशेषेण अनुभवसम्भवे अनुभवस्य सम्भावितत्वे सति तादृश अनुभवं कः जनयति परं ब्रह्म जनयति तत्र अनवधिकादृशे आनन्दजननं परं ब्रह्म अस्ति इदमेव किल परमसाम्यापत्तिः एवं भूतं परं ब्रह्म कथं प्राप्यते इत्यपेक्षायाम् इति ग्रन्थः पूर्वग्रन्थेन किमुक्तं प्रवृत्तिनिवृत्तिपरवाक्यानि साक्षात् प्रयोजनपर्यवसायिनी न भवन्ति साक्षात् प्रयोजनपर्यवसायिनी न भवन्ति प्रवृत्तिनिवृत्तिपराणि वाक्यानि तत्र व्यापारप्रतिपादकानि यावत्पर्यन्तं फलप्रतिपादकानि न भवन्ति तावत्पर्यन्तं प्रयोजनपर्यवसायित्वं नास्ति अत्र तु ब्रह्मप्रतिपादकं वाक्यमेव फलप्रतिपादकं ब्रह्मैव फलम् इति वेदनादिशब्दैः उपासनं ब्रह्मप्राप्त्युपायतया विधीयते इति ग्रन्थेन ब्रह्मप्राप्तिं प्रति ब्रह्मोपासनं कारणम् इति लभ्यते तत्र उदाहरणद्वयम् उच्यते स्ववेश्मनि निधिरस्ति इति वाक्यं यदि श्रूयते निधिसद्भावं ज्ञात्वा तृप्तः सन् पश्चात् तदुपादाने प्रवर्तते तथैव कश्चित् राजकुमारः बालक्रीडासक्तः नरेन्द्रभवनात् निष्क्रान्तः मार्गात् परिभ्रष्टः नष्टः इति राज्ञा विज्ञातः मार्गात् सः परिभ्रष्टः राज्ञा तु सः नास्ति इति विज्ञातः
स्वयं च अज्ञातपितृकः सोऽपि अज्ञातपितृकः जातः राज्ञः पुत्रस्य च तत्र जनकजन्यभावः तु अस्ति। जनकः राजा पुत्रास्तित्वं न जानाति, पुत्रो नष्टः इति सः चिन्तयति, पुत्रस्तावत् मम पिता कः इति न जानाति। केनचित् द्विजवर्येण वर्धितः ऋषिणा वर्धितः अधीतवेदशास्त्रः 16 वर्षः 16 वर्षे अधीतवेदशास्त्रः इति भगवता लिखितं वर्तते। अधीतवेदशास्त्रः 16 वर्षः सर्वकल्याणगुणाकरस्तिष्ठन् पिता ते सर्वलोकाधिपतिः गाम्भीर्य औदार्य वात्सल्य सौशील्य शौर्य वीर्य पराक्रमादिगुणसम्पन्ना त्वामेव नष्टं पुत्रं दिदिक्षुः पुरवरे तिष्ठति इति केनचित् अभियुक्ततमेन प्रयुक्तं वाक्यं शृणोति चेत् कोऽर्थः अस्य इति चेत् अयं तावत् सकलकल्याणगुणाकरः तिष्ठति पुत्रः। तव पिता सर्वलोकाधिपतिः गाम्भीर्यादिगुणसम्पन्नः त्वामेव नष्टं पुत्रं दिदृक्षुः इत्यस्ति पङ्क्तिः। मम एवं भवति नष्टं पुत्रम् इत्यस्य अर्थः नष्टत्वेन अभिमतं पुत्रम् इत्यर्थः। नष्टत्वप्रकारक भ्रमविषयं पुत्रम् इत्यर्थः। यदा मार्गात् भ्रष्टः नष्ट इति राज्ञा विज्ञातः इति पङ्क्तिरस्ति, तदनुसारेण नष्टत्वप्रकारक अभिमानविषयः सः तं पुत्रं दिदृक्षुः पुरवरे तिष्ठति इति केनचित् अभियुक्ततमेन उक्तः सः। तदानीं सः किं चिन्तयति, अहं जीवतः पुत्रो भवामि, मम पिता सर्वसम्पत्समृद्धः इति निरतिशयहर्षसमन्वितो भवति। राजा च किं करोति, स्वपुत्रं जीवन्तम् अरोगम् अतिमनोहरदर्शनं विदितसकलवेद्यं श्रुत्वा अवाप्तसमस्तपुरुषार्थो भवति। अवाप्तसमस्तपुरुषार्थः न वर्तते। अत्र पङ्क्तिषु केचित् विशेषाः सन्ति। षोडशवर्षः इति पङ्क्तिः भोक्तृत्व अवस्थां प्रतिपादयति इति शुभप्रकाशिका। अत्र राजकुमारदृष्टान्तः यः उक्तः वर्तते तत्र बहवः अंशाः शुभप्रकाशिकायां प्रकटिताः। किमर्थं राजकुमारदृष्टान्तः उक्तः, तत्र यानि यानि विशेषणानि उक्तानि भाष्यकारेण तत्र सर्वत्रापि सात्सङ्गमस्ति इति आशयः। तत्र बालक्रीडासक्तः इत्यनेन चेतनानां बाह्यविषये प्रावीण्यं सूचितम्। नरेन्द्रभवनात् निष्क्रान्तः इति कथनेन भगवत्सकाशात् बहिष्ठत्वं लब्धम्। मार्गात् भ्रष्टः इत्यनेन श्रीवैकुण्ठप्राप्तिः तस्य नास्ति इति सूच्यते। तर्हि कर्मणि वा ज्ञाने वा तस्य उपासने वा अन्वयः नास्ति इति सूच्यते। मार्गात् भ्रष्टत्वं नाम कर्मयोगः, ज्ञानयोगः, उपासनं, त्रिषु तस्य अन्वयः नास्ति इति सूच्यते। द्विजवर्येण वर्धितः इत्यनेन आचार्यसम्बन्धः कथितः वर्तते। 16 वर्षः इत्यनेन भोक्तृत्व अवस्था उपलक्षिता वर्तते। सर्वकल्याणगुणाकरः इत्यनेन भगवदभिमतगुणाः तस्य सन्ति। निर्वाणमय एवायमात्मा ज्ञानमयः अमलः इति भगवदभिमताः गुणाः तस्य भवन्ति इत्यर्थः। पिता ते सर्वलोकाधिपतिः इत्यादिना भगवद्गुणानां कीर्तनं कृतम्।
अत्र श्रुतप्रकाशिका स्वारस्यपूर्णा पिता ते सर्वलोकाधिपतिः गाम्भीर्य औदार्य वात्सल्य सौशील्य इत्यादिकमस्ति किल तस्य अर्थवर्णनकाले भगवत्परतया व्याख्यानं कृतं राजपरतया व्याख्यानं न कृतम् अन्यत्रापि कुत्रचित् गाम्भीर्यादिगुणाः सन्ति ते विवृताः वर्तन्ते श्रुतप्रकाशिकायाम् अत्रापि विवरणं दृश्यते गाम्भीर्यादयः उपासकं प्रति सौलभ्य उपयुक्ताः गुणाः शौर्यादयः परत्वान्तर्गताः गुणाः गाम्भीर्य औदार्य वात्सल्य सौशील्य पर्यन्तं सौलभ्य उपयुक्ताः गुणाः शौर्य वीर्य पराक्रमादि गुणाः परत्व उपयुक्त गुणाः इति लिखितं वर्तते गाम्भीर्यं नाम अस्माभिः किम् उच्यते लोके अयम् अत्यन्तं गम्भीरः भवति इत्युक्तौ किञ्चित् परत्वं प्रदर्शयति इति किल अस्माभिः चिन्त्यते परन्तु श्रुतप्रकाशिकायां सम्प्रदान लाघव दीयमान गौरव अनपेक्षत्वम् अयमाशयः सम्प्रदानं नाम यः प्रतिगृहीता सम्प्रदान लाघव दीयमान गौरव अनपेक्षत्वम् अयमाशयः यः प्रतिगृहीता वर्तते तस्य लाघवं तस्य लघुत्वं दीयमानं यदस्ति तद् उत्कृष्टम् एतद्वयमपि न गण्यते अहं भगवान् मया तु सर्वोत्कृष्टमोक्षः दीयते अयं यः स्वीकरिष्यति स तु अत्यन्तं लघुः इति भावना तस्य नास्ति यस्य नास्ति सः गम्भीरः इति लिखितम् भावप्रकाशिकायां उक्तमस्ति गाम्भीर्यशब्दार्थः दशरूपकादौ अन्यथा वर्णितः वर्तते श्रुतप्रकाशिकायां कुतः एवं वर्णनं कृतम् इति चेत् प्रकरणानुरोधेन तथा कर्तव्यम् आपतितम् इति गाम्भीर्यं यत्प्रभावेन विकारो नोपलभ्यते इति सुखादिराहित्यं विकारराहित्यं गाम्भीर्यं जनाः वदन्ति अयम् अत्यन्तं गम्भीरः नाम हासः न भवति दुःखं न भवति एवं यः तिष्ठति अयम् अत्यन्तं गम्भीरः इति उच्यते लोके तथा किल दशरूपकादौ वर्णितम् इति पृष्ट्वा तत्र उक्तमस्ति भगवती यत् सर्वं न प्रसिद्धम् इति कृत्वा भगवती उक्तं विद्यमानं गाम्भीर्यं सम्प्रदान लाघवम् अनन्तरं दीयमानवस्तुनः गौरवं एतदुभय अनपेक्षत्वमेव गाम्भीर्यशब्दार्थः इति औदार्यं दातृप्रतिगृहीतविभागबुद्धिविरयेण प्राप्तं कृतमिति प्रतिपत्तिमत्वम् तत्र अहं दाता अयं प्रतिगृहीता एवं विभागं विना यद् लब्धं तद् मया दत्तम् इति ज्ञानम् इति यद् मया स्वयं अस्ति तद् दत्तम् इति या भावना वर्तते तद् औदार्यम् आत्मात्मीयं दत्वापि ऋणं प्रवृद्धमेव मे इति स्थितिर्वा सर्वं दत्वापि इतोपि मया दातव्यं बहु अस्ति इतोपि दातव्यं बहु अस्ति इति भावना वर्तते किल तदेव औदार्यम् वात्सल्यं दोषेष्वपि गुणत्वबुद्धिः यथा मातुः वत्से दोषेष्वपि गुणत्वबुद्धिः मातुः वत्से यथा या बुद्धिर्वर्तते सा वात्सल्यम् इति उच्यते दोषेषु गुणत्वबुद्धिः तस्य एवम् अर्थवर्णनं न कर्तव्यम् अस्माकं दोषेषु भगवता गुणत्वबुद्धिर्भवति सः भ्रान्तः इति भविष्यति सः भ्रान्तः भगवान् इति भविष्यति अस्य ये दोषाः सन्ति तान् दोषान् सः वस्तुतः गणयति वास्तविकतया परिपश्यति अस्य एतादृशकर्माणि भवन्ति कर्मवशात् एतादृशदोषाः अस्य सन्ति अतः एतादृशदोषाः अस्य सन्ति इति कृत्वा
अयं मया अवश्यं परिपालनीयः। तत्र गुणत्वबुद्धिर्नाम एतादृशदोषाः सन्ति, अतः एव अयं रक्षणीयः। रक्षणे एते गुणाः भवन्ति। अनन्तरं सौशील्यं नाम महतो मन्दैः सह निरन्ध्रेण संश्लेषस्वभावत्वं सौशील्यं। शौर्यं शत्रुमध्ये स्वगृहे एव प्रवेशसामर्थ्यं। स्वगृहे यथा प्रविशति तद्वत् शत्रुमध्ये प्रविशति किल, तदेव शूरत्वं। शूरं भीरुं कविं जडमिति भीरुत्वप्रतियोगी शौर्यं। वीर्यम् अशान्तिः, पराक्रमः विक्रमणम्। अत्र अनुक्तमपि धैर्यम् अनुसन्धेयम् इति। तत्र दिदृक्षुः इत्यस्ति। त्वामेव नष्टं पुत्रं दिदृक्षुः इत्यस्ति किल, भगवत्परतया व्याख्याति। समहात्मा सुदुर्लभः, स महात्मा सुदुर्लभः इति भगवता उक्तं किल, तदत्र स्मर्यते। स महात्मा उपासकः सुदुर्लभः इति गीतायां भगवान् वदति। कोऽर्थः? स दिदृक्षुः इति किल अर्थः। तदेव अत्रापि अभियुक्ततमः इत्युच्यते। तत्र पुरवरं नाम तत्र अन्तर्यामी यः वर्तते तस्य शरीररूपपुरवरम् अथवा श्रीवैकुण्ठक्षेत्रं यद्वा स्वीकर्तुं शक्यते। अभियुक्ततमः इत्यस्ति। अभियुक्ततमः इत्यस्य व्याख्यानं भगवद्ज्ञानप्रदाः यः आचार्यः स एव अभियुक्ततमः। तस्य तत्त्वम् अभियोगविशेषात् स्यात् इति जैमिनिसूत्रम्। व्याकरणाधिकरणे अभियोगः इति महान् गुणः। अभियोगः येषां वर्तते अभियुक्ता। तत्र रासेन्द्रसारेषु एवम् अभियुक्ताः इति प्रयुज्यते आचार्यैः। अभियुक्तशब्दस्तु अभियुक्तत्व महान् गुणः। तस्य तत्त्वम् अभियोगविशेषात् स्यात् इति सूत्रमस्ति व्याकरणाधिकरणे सूत्रम्। तत्र अर्थः एवं वर्तते। अयं शब्दः साधुः, अयं शब्दः न साधुः इति साधुत्वविवेचन चातुर्यमस्ति किल, अभियोगः। तत्त्वं नाम साधुत्वम्, अभियोगविशेषात् विवेचन चातुर्यवशात् भवति। अत्र अभियुक्ततमाः आचार्याः भावप्रकाशिकायां लिखितम्। आचार्याध्येयविद्या विद्या साधिष्ठं प्रापते इत्यस्ति। आचार्यसकाशात् विद्या यदि स्वीक्रियते तदानीमेव साधिष्ठं साधुत्वं साधुतमत्वं साधुतां प्राप्नोति इत्यर्थः। कः आचार्यः? यः उपनीय अध्यापनं करोति स एव आचार्यः। तस्य सकाशादेव कर्तव्यम् इत्युक्तम्। परन्तु यदि आचार्यः न लभ्यते तर्हि अनाचार्यसकाशे गृहीतुं शक्यते इति लिखितम्। तद् किञ्चित् विचारणीयं नाम तत्र आलोचना कर्तव्या। उदाहरणं तैः लिखितमस्ति। सद्विद्यायां तेन किं कृतं? श्वेतकेतुना आगत्य स्तब्धः सः आसीत् इति कृत्वा उत्तमादेशः अप्राक्ष्य येन श्रुतं भवति इति पृष्टं। किं समाधानमुक्तं तेन? ते यदि अवेदिष्यन् नवे नूनम् अवेदुषु। मम गुरवः न जानन्ति स्म। यदि जानन्ति स्म तर्हि तु वदन्त्येव। तैः नोक्तम् इत्युक्तं। तर्हि भवानेव वदतु इत्युक्तं। तर्हि अयमेव उक्तवान्। परन्तु अयं न गुरुः।
गुरुस्तो उपनय्य अध्यापयिता अयं नास्ति किल इति भावप्रकाशिकायां लिखितं। यदि आचार्यः नास्ति तर्हि अन्येनापि वक्तुं शक्यते इति। तर्हि इदं कथं भवति? वेदान्तविद्या यस्य कस्यापि हृदये गत्वा ग्रहीतुं शक्यते इति भावप्रकाशिकायाः अभिप्रायः वा? तथा नास्ति। उपनीय यः अध्यापयति सः मुख्य आचार्यः। तस्य सविधे कर्तुं न शक्यते चेत् अन्यस्य सविधे कर्तुं शक्यते इत्यर्थः। इदानीम् अस्माभिः तथैव किल क्रियते। अतः सः अनाचार्यः इति अत्र लिखितमस्ति। अनाचार्यशब्दस्य उपनीय यः अध्यापयिता तद्भिन्नः इत्यर्थः। सः मम अनाचार्यः इति अस्माभिः न वक्तव्यं किल। सः उत्कृष्टः आचार्यः। पश्चात् तदुपादाने च प्रयतते पश्चात् तावुभौ सङ्गच्छेते इति। तावुभौ सङ्गच्छेते इत्यनेन मुक्तिः उच्यते। वस्तुगोचरस्य वाक्यस्य तज्ज्ञानमात्रेण पुरुषार्थपर्यवसानादिति ग्रन्थः। तत्र उच्यते परिनिष्पन्नवस्तुगोचरं यद् वाक्यं तद्वाक्यं तज्ज्ञानमात्रेण पुरुषार्थपर्यवसायी भवति। वस्तुसत्यत्वे प्रमाणं न भवति। कश्चित् एवं स्तौति भवान् महान् विद्वान् इत्यादि स्तुतिः तत्र प्रयुज्यते। अर्थसत्यत्वे प्रामाण्यं तस्य वाक्यस्य नास्ति, परन्तु पुरुषार्थपर्यवसानमस्ति। आनन्दः भवति श्रोतुः। बालातुराद्युपच्छन्दवाक्यवत् न अर्थसद्भावे प्रामाण्यम् इति पूर्वपक्षः। तत्र उच्यते तदसत् अर्थसद्भावाभावे निश्चिते ज्ञातोऽप्यर्थः पुरुषार्थाय न भवति। भाष्यकाराणां सिद्धान्तः दृश्यताम्। अर्थसद्भावाभावे निश्चिते सति अर्थसद्भावः नास्ति इति निश्चितं चेत् अर्थः ज्ञातश्चेदपि पुरुषार्थाय न भवति। कश्चित् भृत्यः वर्तते, तस्य विषये अस्माभिः किञ्चित् कार्यम् अपेक्षते। वयं किं कुर्मः? भवानेव यजमानः इति तस्य स्तोत्रं कुर्मः। तेन सन्तोषः प्राप्यते किल। अर्थसद्भावः तेन निश्चितः किल। तदानीं तेन तस्य तु पुरुषार्थः सन्तोषः वर्तते किल इति प्रश्नः भवति। ज्ञायते वा न वा? तथा नास्ति। सः जानाति अनेन मिथ्या उच्यते। अर्थसद्भावः निश्चितः तेन निश्चितः, परन्तु तस्य पुरुषार्थः आनन्दः कथं भवति इति चेत् सः इदमपि जानाति अयं कार्यार्थं मां स्तौति। एतादृशशब्दः उच्यते चेत् मम सन्तोषः भवति, मम प्रीणनम् अयं करोति इति सः ज्ञात्वा सन्तुष्टो भवति। इति ज्ञात्वा अयं सन्तुष्टो भवति। एतावत् ज्ञातं वा? ज्ञातोऽप्यर्थः पुरुषार्थाय न भवति। बालातुरादीनामपि अर्थसद्भावभ्रान्त्या हर्षाद्युत्पत्तिः। बालातुरादीनाम् उपच्छन्दनवाक्येन तत्र हर्षोत्पत्तिः भवति किल इति चेत् अर्थसद्भावभ्रान्त्या भवति। तत्र अर्थसद्भावो नास्ति इति ज्ञानं यदि भवति तदानीं हर्षादयो निवर्तेरम् इत्युक्तम्। कस्यचित् आतुरः वर्तते, वैद्यो वदति तव कोऽपि क्लेशः नास्ति, दिनचतुष्टये भवान् तत्र आरोग्यं प्राप्स्यति इति वदति, आनन्दम् अनुभवति। यदि किञ्चित् कालानन्तरं सः जानाति अनेन मिथ्या उच्यते, मदीयः रोगः अत्यन्तं प्रबलः इति जानाति, तदानीं तु पुनः आगत्य वैद्यः वदति चेदपि तस्य मुखे विकासः कोऽपि न भवति। औपनिषदेष्वपि वाक्येषु
ब्रह्मास्तित्व तात्पर्य अभाव निश्चयः इति भवति तदानीं ब्रह्मज्ञानं भवति चेदपि पुरुषार्थ पर्यवसानं न स्यात्। इदं वाक्यं ब्रह्मास्तित्व प्रतिपादकं प्रतिपादन तत्परं नास्ति। इदं वाक्यं ब्रह्मास्तित्व प्रतिपादन तत्परं नास्ति इति तस्य ज्ञानं भवति चेत् सकलकल्याणगुणाकरः परमात्मा श्रीमन्नारायणः तिष्ठति इति ज्ञानेन पुरुषार्थः कोऽपि न भवति। श्रुतप्रकाशिकात् दृश्यताम् वेदान्तवाक्यानां न अर्थसद्भावे प्रामाण्यमस्ति इति प्रतिज्ञा अर्थसद्भाव अभावेपि पुरुषार्थपर्यवसानादिति हेतुर्विवक्षितः। वेदान्तवाक्यानि अर्थसद्भावे न प्रमाणानि अर्थसद्भाव अभावेपि पुरुषार्थपर्यवसितत्वात् अर्थसद्भावाभावेपि पुरुषार्थपर्यवसानत्वात् तत्र उच्यते अर्थ असद्भाव निश्चयाभावः उपाधिः। अतः यतो वा इमानि भूतानि जायन्ते इत्यादि वाक्यं निखिलजगदेककारणं निरस्तनिखिलदोषगन्धं सार्वज्ञ सत्यसङ्कल्पत्वादि अनन्तकल्याणगुणाकरम् अनवधिकातिशयानन्दं ब्रह्म अस्तीति बोधयतीति सिद्धम्। अत्र निगमनं करोति चत्वार्यपि अधिकरणानि शास्त्रारम्भोपत्यै भवन्ति। शास्त्रारम्भोपत्ति चतुरधिकरणी पेटिकेयं प्रवृत्ता इत्यस्ति। अतः शास्त्रारम्भोपत्यै चतुरधिकरणी रूपा पेटिका जाता। तत्र अवान्तरपेटिका द्वयं भवतु, एका पेटिका चतुरधिकरणी तत्र शास्त्रोपोद्घातः इत्युच्यते। तत्र मेघनादादिसूरयस्तु शास्त्रारम्भार्थमेकं तृतीयमपि परं शास्त्रमित्याहुरेके इत्युक्तत्वात् तैः द्वितीयाद्यधिकरणम् अपि शास्त्रमेव इति वदन्ति मेघनादादिसूरयः। परन्तु प्रायः प्राचीनानां सिद्धान्तः अयमेव। अतः यतो वा इमानि भूतानि इत्यादि वाक्यं निखिलजगदेककारणं निरस्तनिखिलदोषगन्धं सार्वज्ञ सत्यसङ्कल्पत्वादि अनन्तकल्याणगुणाकरम् अनवधिकाध्यानन्दं ब्रह्मास्ति इति बोधयतीति सिद्धम्। तत्र भगवता इयं चतुस्सूत्री परमते न सम्भवति इति प्रतिपादितं वर्तते। इयं चतुस्सूत्री परमते न सम्भवति यादवप्रकाशमतेपि न सम्भवति इति अत्र श्रुतप्रकाशिकायां भगवता अत्र श्रुतप्रकाशिकायां विस्तरेण परमते चतुस्सूत्री न घटते इत्युक्तं वर्तते। अनन्तरं यादवप्रकाशमते तापत्रयापहतिः तत्र तैः पूर्ववृत्तम् इत्युच्यते। तापत्रयापहतिं साधनानां चतुष्कं काण्डेऽस्मिन् पूर्ववृत्तं कथयति। तत्र तापत्रयापहतिवितरे साधनानां चतुष्कम् इति तत्र तापत्रयाविहतिं केचित् पूर्ववृत्तं वदन्ति इति तत्र उक्तमस्ति। एतत् सर्वं तत्र खण्डितं वर्तते। इतः परम् ईक्षत्यधिकरणम् ईक्षत्यधिकरणम् आरभ्य शास्त्रं वर्तते। अयं समन्वयाध्यायः जगत्कारणवाक्यानां ब्रह्मणि समन्वयः क्रियते। सदैव सौम्येदमग्रासेकमेवाद्वितीयम् इत्यादि वाक्यानि जगत्कारणवादी वाक्यानि तेषां ब्रह्मणि समन्वयः क्रियते इति कृत्वा अस्य अधिकरणस्य शास्त्रस्य प्रथमाध्याये सङ्गतत्वम्। तर्हि समन्वयाधिकरणस्य कथं सङ्गतिः अध्यायसङ्गतिः
जगत्कारणवादिवाक्यं तत्र किमपि न विचारितं किल इति चेत् तत्र जन्माद्यधिकरणेन शास्त्रविरुद्धाधिकरणस्य सङ्गतिः वर्तते। शास्त्रविरुद्धाधिकरणेन साकं समन्वयाधिकरणस्य सङ्गतिः वर्तते इति कृत्वा समन्वयाधिकरणस्य साक्षात् जगत्कारणवादि वाक्यविचारपरत्वाभावेपि न दोषः। यद्यपि तत्त्वसमन्वयादित्यनेन सर्वाणि वेदान्तवाक्यानि विचारितानि, तर्हि जगत्कारणवादिवाक्यान्यपि विचारितानि किल, तर्हि अध्यायसङ्गतिः भवति किल इति वक्तुं शक्यं, परन्तु तत् तथा कथम् अन्वादित्योक्तिः भवति। जगत्कारणवादिवाक्यमेव आश्रित्य यत्र विचारः क्रियते तत्रैव सङ्गतिः वक्तव्या। तत्त्वसमन्वयादित्यत्र सर्वं शास्त्रम् आश्रित्य प्रवृत्तिः कृता अधिकरणस्य, अतः एवं वक्तव्यं तत्र उपोद्घातत्वेन सङ्गतिः इति। प्रथमादिकरणान्तरेण समन्वयादिकरणस्य कुतः? सिद्धार्थे व्युत्पत्तिरेव नास्ति। सिद्धार्थे व्युत्पत्तिर्नास्ति इति प्रथमाधिकरणे समर्थितं। सिद्धार्थे व्युत्पत्तिः अस्ति इति समर्थने अनन्तरं तथापि तत्र ब्रह्म ज्ञातुं न शक्यते, स्वरूपप्रतिपत्तिर्न भवति इति किल प्रश्नः भवति। तत्त्वसमन्वयादि सूत्रं स्वरूपे प्रतिपन्ने सति अनन्तरं प्रवृत्तं, ब्रह्मणः स्वरूपं प्रतिपन्नम् इति पूर्वपक्षी स्वीकरोति, परन्तु स्वरूपप्रतिपत्त्या किं प्रयोजनम्? प्रयोजनरहितं शास्त्रं तावत् व्यर्थं भवति किल। अतः व्यर्थत्वप्रयुक्त अप्रामाण्यमेव अत्र शङ्कितम्। अत्र अनन्तराधिकरणसङ्गतिः का इति चेत् चतुस्सूत्रीय शास्त्रस्य नाम वेदान्तवाक्यगणस्य ब्रह्मणि प्रामाण्यम् अस्ति वा इति विचारः कृतः। इदानीं प्रमेयविचारः क्रियते इति चतुरधिकरण्या साकं सङ्गतिः। इदानीं प्रमेयपरीक्षा क्रियते, प्रमेयविशेषपरीक्षा क्रियते इति। तत्र अवान्तरसङ्गतिः काचित् वक्तव्या। चतुरधिकरण्या साकं सङ्गतिश्चेत् पूर्वं प्रामाण्यविचारः कृतः, इदानीं प्रमेयविचारः क्रियते इति वक्तुं शक्यते। अनन्तराधिकरणसङ्गतिः का इति चेत् पूर्वं ब्रह्मणः पुरुषार्थत्वेन अविधेयत्वेन अन्वयः उक्तः, नाम पुरुषार्थभूतस्य ब्रह्मणः मुख्यवृत्त्या प्रतिपादनं शास्त्रे वर्तते इति प्रतिपादितम्। इदानीं पूर्वपक्षी वदति इदं शास्त्रं प्रधानप्रतिपादकं वर्तते, प्रधानं तु पुरुषार्थः इति साङ्ख्योऽपि न वदति, प्रधानस्य त्यागः एव पुरुषार्थः इति सः वदति। एवञ्च पुरुषार्थभूतं ब्रह्म शास्त्रप्रतिपाद्यमिति पूर्वाधिकरणेन उक्ते शास्त्रम् अपुरुषार्थभूतं प्रधानं किल वदति इति आक्षेपेण सङ्गतिः। इयम् अवान्तरसङ्गतिः। इदमाम्नायते छान्दोग्ये सदैव सौम्येदमग्रासीत् एकमेवाद्वितीयम् इति अस्ति। अत्र ततः पूर्वमुक्तं यतो वा इमानि इत्यादि जगत्कारणवादिवाक्यप्रतिपाद्यं सर्वज्ञं सर्वशक्ति समस्तहेयप्रत्यये कल्याणगुणैकतानं ब्रह्म जिज्ञास्यमित्युक्तम्। इदानीं जगत्कारणवादिवाक्यानाम् आनुमानिकप्रधानादिप्रतिपादन अनर्हता उच्यते। आनुमानिकप्रधानप्रतिपादन अनर्हता इति अस्ति। प्रधानं नाम प्रकृतिः, प्रकृतेः आनुमानिकत्वम् इति नाम। आनुमानिकत्वं नाम अनुमानसिद्धत्वं। तत्र कश्चित् पृच्छति अनुमानेन सिद्धं प्रधानं शास्त्रेण उच्यते इति पूर्वपक्ष एव अयुक्तः। शास्त्रोक्त्वादि अधिकरणे
जगत्कारणस्य वस्तुनः शास्त्रैकसमधिगम्यत्वम् उक्तम् अनुमानसिद्धस्य शास्त्रेण प्रतिपादने शास्त्रस्य अप्रामाण्यं भवति किल इति प्रश्नः। तत्र समाधानम् उच्यते शुक्लप्रकाशिकायां, भोः अप्राप्तेतु शास्त्रम् अर्थवत् इति केन उक्तम्? पूर्वमीमांसकेन उक्तम्। अतः शास्त्रस्य अप्रामाण्यं भविष्यति इति पूर्वपक्षे जाते शास्त्रेणैव परब्रह्म अवसेयम्, अनुमानेन ईश्वरसिद्धिः न भवति इति तत्र कथितम्। इदानीं किम् उच्यते? आनुमानिकं प्रधानं तत्र जगत्कारणं भवतु इति पृच्छते। आनुमानिकं प्रधानं जगत्कारणं भवतु इति पृच्छते चेत्, तर्हि अनुमानसिद्धस्य प्रधानस्य शास्त्रवेद्यत्वं भवतु इति पूर्वपक्षे एव अयुक्तः। अप्राप्ते शास्त्रम् अर्थवत् इति पूर्वमेव उक्तं किल इति चेत् सः मीमांसकः तथा वदति। वयं तु साङ्ख्याः, अस्माकं तु अप्राप्ते शास्त्रम् अर्थवत् इत्यादि न्यायः अस्माकं नास्ति। अतः अनुमानसिद्धं प्रधानमेव शास्त्रेण जगत्कारणतया प्रतिपाद्यताम् इति पूर्वपक्षः युज्यते। इदमां नायते छान्दोग्ये सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयं तदैक्षरबहुस्यां प्रजायै इति तत्तेजोऽसि इत्यादि। तत्र सन्देहः, किं सच्छब्दवाच्यं जगत्कारणं परोक्तम् आनुमानिकं प्रधानम् उत लक्षणं ब्रह्म इति। अत्र जगत्कारणवादी वाक्यानि विचार्य वाक्यानि भवन्ति। सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम्, आत्मा वा इदमेक एव अग्र आसीत्, ब्रह्म वा इदमेकमेव अग्र आसीत् इति सामान्यशब्दघटितानि जगत्कारणवादी वाक्यानि यानि भवन्ति तानि वाक्यानि अत्र विचार्यन्ते। सद्विद्या इति उपलक्षणम्। सामान्यशब्दाः परमात्मपराः इति निर्णयः अत्र क्रियते। अयं पादः अयोगव्यवच्छेदपादः। अयोगव्यवच्छेदपादः इति कथम् इति वदामि। जगत्कारणत्व अयोगः ब्रह्मणि व्यवच्छिद्यते इति स्थितिः। तत्र सन्देहः, किं सच्छब्दवाच्यं जगत्कारणं परोक्तम् आनुमानिकं प्रधानम् इति। परोक्तं सांख्योक्तम् आनुमानिकं प्रधानं किं जगत्कारणम् उक्तलक्षणं ब्रह्म इति। उक्तलक्षणं नाम सर्वज्ञत्वादिलक्षणं ब्रह्म। तत्र पूर्वपक्षस्य सङ्ग्रहः क्रियते। किं प्रधानमिति, किं प्राप्तं प्रधानमिति, कुतः सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इति आरभ्य इदं शब्दवाच्यस्य चेतनभोग्यभूतस्य सत्त्वरजस्तमोमयस्य इति ग्रन्थः। अत्र पश्यन्तु, सदैव सौम्य इदम् अग्र आसीत् एकमेवाद्वितीयम् इत्यस्ति। इदं शब्देन चेतनभोग्यभूतं वस्तुजातम् उच्यते। इदं वस्तुजातं सर्वमपि सत्त्वरजस्तमोमयम् वेदादि नाना रूपं वर्तते। अस्य कार्यावस्थापन्नस्य कारणावस्था सच्छब्देन उच्यते। सदैव सौम्य इदम् अग्र आसीत् एकमेव अद्वितीयम् इत्युच्यते। अग्रे आसीत् इति कथनेन कारणावस्था उच्यते। इदम् अग्रे सदैव आसीत् इति चेत् तर्हि किम् आयाति? कार्यावस्थापन्नस्य भोग्यभूतस्य अस्य नानाविधविकारस्य सत्त्वरजस्तमोमयस्य कारणावस्थापन्नं वस्तु सच्छब्देन उच्यते। कार्यकारणयोः अभेदः। कारणस्य अवस्थान्तरापत्तिरेव कार्यता।
सांख्यमते अभिव्यक्तिः इति उच्यते। सांख्यमते कारणं पूर्वमेव कार्यविशिष्टं भवति। कारकव्यापारादिना कार्यस्य अभिव्यक्तिः इदानीं वर्तते। कारकव्यापारात् पूर्वमपि कार्यमस्ति। कारणे मृदि घटोऽस्ति, सः घटः कारकव्यापारेण अभिव्यज्यते इति सांख्यमतम्। ज्ञातं वा? इति सांख्यमतम्। कारणभूतद्रव्यस्य अवस्थान्तरापत्तिरेव कार्यता इति भाषितं, तथापि सांख्यमतरीत्या अस्य समन्वयः कर्तव्यः। अवस्थान्तरापत्तिः इत्युक्तौ अभिव्यक्त्य घटत्वावस्थापत्तिः मृदः भवति। एवञ्च सत्त्वरजस्तमोमयस्य अस्य चेतनभोग्यभूतस्य जगतः कारणावस्थापन्नं वस्तु अपि तथैव भविष्यति। यद्द्रव्यं यत्स्वभावं कार्यावस्थं तत्स्वभावं तदेव द्रव्यं कारणावस्थं। द्रव्यभेदः न वक्तव्यः। यद्द्रव्यं यत्स्वभावं कार्यावस्थं तत्स्वभावं द्रव्यमेव कारणावस्थमिति स्वीकर्तव्यम्। एवञ्च सत्त्वरजस्तमोमयं कार्यं भवति। सत्त्वरजस्तमोमयमेव कारणावस्थम् इति वक्तव्यम्। एवञ्च सच्छब्दवाच्यं सत्त्वरजस्तमोमयमेव वस्तु वक्तव्यम्। सत्त्वरजस्तमोमयमेव वस्तु कारणावस्थम् इति वक्तव्यम्। अत्र पश्यतु, कश्चित् शब्दः प्रयुक्तः गुणसाम्यावस्थम्, नाम गुणत्रयसाम्यावस्थं प्रधानमेव हि कारणम्। तर्हि किम् आयाति? इदानीं दृश्यमानं भोग्यजातं सर्वमपि सत्त्वरजस्तमोमयं वर्तते। तस्य कारणावस्थं वस्तु तदेव भवेत्, कार्यकारणयोः अभेदात्। परन्तु अवस्थाभेदः स्वीकर्तव्यः। अवस्थाभेदे स्वीकृतेपि सत्त्वरजस्तमोमयत्वं तु न गच्छति, स्वभावस्तु स एव भविष्यति। कार्यकारणयोः स्वभावभेदस्तु न त्यज्यते। परन्तु अवस्थाभेदः वक्तव्यः किल? ताम् अवस्थां प्रतिपादयति गुणत्रयसाम्यावस्थम् इत्यनेन। तत्र गुणत्रयमपि यदा साम्ये भवति तदानीं प्रकृतिः इत्युच्यते, मूलप्रकृतिः इत्युच्यते। मूलप्रकृतिरेव प्रधानम् इत्युच्यते। तदेव उपसंहृतसकलविशेषं सन्मात्रम्। अस्तु, भोग्यजातं सर्वं सत्त्वरजस्तमोमयं, तस्य कारणभूतं वस्तु सर्वमपि, तस्य कारणभूतमपि वस्तु तदेव द्रव्यं कारणावस्थं भवति, सत्त्वरजस्तमोमयं भवति। अवस्थाविशेषः कः इत्येतत् साम्यावस्था। तत्र इदानीं तु विषमावस्था वर्तते गुणत्रयस्य, एतत् अङ्गीक्रियते। परन्तु श्रुतौ सत् इति शब्दः प्रयुक्तः कथम् इति चेत् तदेव उपसंहृतसकलविशेषं सन्मात्रमिति, सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयमित्यभिधीयते। उपसंहृतसकलविशेषं तदेव उपसंहृतसकलविशेषं। तत्र सकलविशेषाणाम् उपसंहारः, सकलविशेषाणाम् उपसंहारः यदि भवति सत् इत्युच्यते। तदेव प्रधानमेव उपसंहृतसकलविशेषं। वियदादयः सकलविशेषशब्देन कथ्यन्ते। एते सर्वेपि तत्र उपसंहृताः, नाम अन्तर्लीनाः। तादृश सकलविशेषवद्द्रव्यं सत् इत्युच्यते, सन्मात्रं भवति। सन्मात्रम् इत्यनेन किं भवति? कदाचित् असत्त्वं तस्य नास्ति। सत् नाम प्रामाणिकम्।
प्रमाणसिद्धं सन्मात्र तत् प्रामाणिकमेव वर्तते सन्मात्रम् इत्यनेन सन्मात्रम् इति यतः सन्मात्रं नाम तुच्छव्यतिरिक्तं यतः सन्मात्रम् अत एव तदेव सौम्येनमग्राधि एकमेवाद्वितीयम् इत्युच्यते तत्र सन्मात्रम् इति इत्यत्र इति हि हेतौ इति श्रुतप्रकाशिका तत्र सदेव इति श्रुतौ एवकारः सदेव असत्त्वव्यावृत्तिं करोति कदाचित् असत्त्वं भवति इति न चिन्तनीयं सर्वदा सदैव भवति एवञ्च उपसंहृतसकलविशेषं तद् वस्तु सच्छब्देन उच्यते सच्छब्देन नाम तत्र सत्त्वापेक्षया अन्यः विशेषः कोऽपि नास्ति तद्वस्तु अस्ति इत्येव अन्ये विशेषाः सर्वेपि उपसंहृताः भवन्ति इति द्योतनार्थं सच्छब्दप्रयुक्तः तदेव च कार्यकारणयोः अनन्यत्वम् तत्र वदति यतः एवम् उक्तम् अतएव कार्यकारणयोः अनन्यत्वं सिद्ध्यति अत्र अयम् आशयः प्रधानस्य सच्छब्दवाच्यत्वादेव इति कथनेन प्रधानव्यतिरिक्तस्य सच्छब्दवाच्यत्वमत्र नोक्तं किल प्रधानव्यतिरिक्तस्य चेतनस्य सच्छब्दवाच्यत्वं नोक्तम् प्रधानव्यतिरिक्तस्य चेतनस्य सच्छब्दवाच्यत्वम् उक्तं चेत् कार्यकारणयोः अनन्यत्वं न भविष्यति इत्यर्थः अत्र साधनं न क्रियते हि कार्यकारणयोः अनन्यत्वसिद्धिः इति आपादनं यतः कार्यकारणयोः अनन्यत्वं पूर्वमेव उक्तमस्ति प्रधानस्य कारणस्य प्रधानेन उक्तम् एवकारः अन्यत्र योजनीयः प्रधानस्यैव सच्छब्दस्य वाच्यत्वात् प्रधानस्य सच्छब्दवाच्यत्वम् उच्यते चेदेव कार्यकारणयोः अनन्यत्वं सिद्ध्यति अन्यथा कार्यकारणयोर्भेदः भविष्यति यदि प्रधानभिन्नं सच्छब्दवाच्यं स्यात् तर्हि कार्यकारणयोः युक्तिसिद्धम् अनन्यत्वं भज्येत इदानीं प्रधानकारणत्वेन युक्त्यन्तरेण उपपादयितुम् आह इत्यस्ति उपपादयितुम् आह इत्यस्ति किल इदम् उपपादनं नास्ति तत एव इति उपपादनं नास्ति तथा सति इति उपपादनं तद् उपपादनार्थं तत एवेत्याह तत्र उपपादनार्थं तत एव इति आह तदेवेतेन पूर्वोक्तपरामर्शः क्रियते यदि सच्छब्दवाच्यं प्रधानभिन्नं स्यात् तर्हि कार्यकारणयोः भेदः स्यात् चेतनं सच्छब्दवाच्यं भोग्यजातं तावत् कार्यम् इति स्यात् सरियाबिट्टु स्यात् तथा सत्येव इदं च स्पष्टं यदि कार्यकारणयोः तथैव च कार्यकारणयोः अनन्यत्वं नाम तथैव तथा सत्येव कार्यकारणयोः अनन्यत्वं भविष्यति इति प्रथमार्थः द्वितीयार्थः यद्वा इत्यनेन किमुक्तं यद्वा इत्यनेन असत्कार्यवादप्रतिक्षेपाच्च अनन्यत्वं सिद्धम् इति उक्त्वा तथा सति इत्यनेन हेत्वन्तरञ्च तथा सति इति द्वितीयव्याख्यायां तथा सति इति हेत्वन्तरम् प्रथमव्याख्यायां युक्त्यन्तरम् उपादयितुम् इत्यत्र युक्त्यन्तरं तथा सत्येव इति उक्त्यन्तरं तदर्थं पूर्वोक्तपरामर्शः तथैव इत्यनेन क्रियते अन्यथा यथा सौम्येकेन मृत्पिण्डेन इत्यादि मृत्पिण्ड तत्कार्य दृष्टान्त दाष्टान्तिकयोः वैरूप्यञ्च यथा सौम्येकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् पाचारं मणं वितारो नामधेयं मृत्तिकेत्येव सत्यं यथा सौम्येकेन लोहमयिना सर्वं लोहमयं विज्ञातं स्यात् यथा सौम्येकेन नक्तनीकृन्तनेन सर्वं काष्णायितं विज्ञातं स्यात् इति तत्र मृत्पिण्ड तत्कार्य दृष्टान्त दाष्टान्तिकयोः वैरूप्यं स्यात् अत्र केवलनिमित्तत्ववादिनः माध्वाः एवं वदन्ति अत्र
येनाश्रुतं श्रुतं भवति इति येन श्रुतेन अश्रुतमपि श्रुतप्रायं भवति ज्ञातप्रायं भवति अस्मिन् ग्रामे देवदत्ते प्रधाने ज्ञाते तदितरे सर्वे ज्ञातप्रायाः भवन्ति तत्र एवं सादृश्यात् प्राधान्यात् अन्यापि युक्तिः मध्वाचार्यैः उक्ता वर्तते अत्र एका युक्तिः तैः उच्यते अत्र दृष्टान्ताः तावत् अनुरूपाः न सन्ति प्रकृतिकारणत्ववादे प्रकृतिविकृतिभावे अनुरूपाः न भवन्ति पश्यन्तु एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं स्यात् एकेन लोहमणिना सर्वं लोहमयं विज्ञातं स्यात् तत् कथं भवति लोहमणिनिर्मितानि वस्तूनि ज्ञातानि स्युः सर्वं लोहमयं कथं विज्ञातं स्यात् मृत्पिण्डेन तन्मृत्पिण्ड निर्मितं सर्वं विज्ञातं स्यात् एकः मृत्पिण्डः तेन एकेन मृत्पिण्डेन लोके मृत्पिण्डनिर्मिताः सर्वे पदार्थाः ज्ञाताः भवन्ति वा मृत्वेव तु एतन्निर्मिताः पदार्थाः कारणस्य अनुवृत्त्या ज्ञाताः भवन्ति अन्ये सर्वे ज्ञाताः न भवन्ति एवं दृष्ट्वा तत्रापि कथं च उपपत्तिः कर्तुं शक्यते भवतः नखनिकृन्तनेन इत्यस्ति किल नखनिकृन्तनम् इति कश्चित् वस्तुविशेषः विकारः येन नखनिकृन्तनं क्रियते तेन सर्वं काष्ठाय कथं विज्ञातुं स्यात् नखनिकृन्तनं स्वयं विकारभूतं वस्तु मृत्पिण्डस्तावत् प्रकृतिः तेन मृत्पिण्डेन घटः शरावः अन्यः पदार्थः कर्तुं शक्यते नखनिकृन्तनं स्वयं विकृतिपदार्थः किल इत्यादिकं पृच्छते महान् विचारः वर्तते अत्र गूढार्थसङ्ग्रहे ततः प्रतिज्ञादृष्टान्तरूपेण अनुमानवेषमेव चेदं वाक्यमिति सच्छब्दवाच्यम् आनुमानिकमेव इति अत्र यथा सौम्येकेन मृत्पिण्डेन इत्यत्र दृष्टान्तः उक्तः येनाश्रुतं श्रुतं भवति अमृतं वद अविज्ञातं प्रतिज्ञा कृता प्रतिज्ञादृष्टान्तौ च कुत्र भवतः अनुमाने किल भवतः एवं प्राप्ते अभिधीयते ईक्षतेर्नशब्दम् इति यस्मिन् शब्द एव प्रमाणं न भवति तदशब्दम् शब्द एव प्रमाणं शब्दैकप्रमाणकत्वं न चेत् तत्र किमन्यत् प्रमाणम् आनुमानिकम् इत्याह आनुमानिकम् शब्दैकप्रमाणकत्वं तत्र नास्ति प्रकृतौ शब्दैकप्रमाणकत्वं नास्ति किल ब्रह्मणि शब्दैकप्रमाणकत्वमस्ति प्रकृतौ शब्दैकप्रमाणकत्वं नास्ति अतः यस्मिन् शब्द एव प्रमाणं न भवति तद् अशब्दम् आनुमानिकं प्रधानमित्यर्थः अत्रैव श्रुतप्रकाशिकायाम् उक्तम् आनुमानिकं कथं शास्त्रप्रतिपाद्यम् इति पूर्वपक्षः प्रचलति इति चेत् वयं साङ्ख्याः अस्माकं तु अप्राप्ते शास्त्रमर्थवति न्यायः नास्ति इति कथितं वर्तते तत् जगत्कारणवादिवाक्यप्रतिपाद्यं पश्यन्तु मया पूर्वमुक्तं समीचीनम् अशब्दं न जगत्कारणवादिवाक्यप्रतिपाद्यं जगत्कारणवादिवाक्यप्रतिपाद्यम् अशब्दं न अत्र कश्चित् प्रश्नः अशब्दमिति कुतः उच्यते प्रधानमिति वक्तुं शक्यते किल प्रधानमिति वक्तुं शक्यते किल अशब्दमिति कुतः उक्तम् चेत् तत्र शब्दः एव प्रमाणं न भवति इति श्रुतप्रकाशिकायाम् उक्तम् केचित् तावत् शब्दप्रमाणमेव न भवति इति व्याचक्षते इति भावप्रकाशिकायाम् एवकारस्य भिन्नक्रमत्वं स्वीकृतम् एवञ्च शब्दः प्रमाणमेव न भवति
सम्यक् अत्र विचारः कृतः। घटपटवति भूतले अघटमिति प्रयोगोपत्तेः शब्द एव प्रमाणं न भवति इति अवधारणगर्भतया व्याख्यानम् अतिक्लिष्टम्। तथा सति घटपटवति भूतले अघटमिति प्रयोगापत्तेः प्रयोग उपपत्तेः इति अस्ति। अत्र प्रयोगापत्तेः इति भावप्रकाशिकायां स्यात्। अस्तु, अत्र प्रकृतमनुसरामः। प्रधानम् इति शब्दः कुतः नोक्तः इति चेत् अत्र प्रधानमित्यनुक्त्वा सूत्रकारः अशब्दम् इति कुतः उक्तवान् इति चेत् सूत्रे पूर्वपक्षं सूचयितुं सः इच्छति। सूत्रे अशब्दम् इत्यनेन पूर्वपक्षस्यापि सूचनं कर्तव्यं। ते तु शब्दावेद्यत्वं स्वीकुर्वन्ति, शब्दप्रमाणकत्वाभावं तत्र स्वीकुर्वन्ति प्रधाने। एवं पूर्वपक्षस्य द्योतनार्थम् अशब्दम् इत्युक्तम्। तत्र द्विधापि गतिरस्ति। यस्मिन् शब्द एव प्रमाणं न भवति इति अस्ति किल। शब्दः एव प्रमाणं न भवति, शब्दभिन्नमपि प्रमाणं भवति इति मूलस्य यथाश्रुतार्थः। परन्तु केचित् शब्दप्रमाणमेव न भवति इति कुर्वन्ति। तन्मतरीत्या शब्दप्रमाणकत्वाभावः वक्तुं शक्यते। कथञ्चित् भवतु, तत्र पूर्वपक्षस्य सूचना अत्र कर्तव्या इति तेषाम् अभिप्रायः। कुतः ईक्षतेः सच्छब्दवाच्यसम्बन्धि व्यापारविशेष अभिधायिनः ईक्षतेर्धातोः श्रवणात्। एवं वदति, सच्छब्दवाच्य पदार्थः कश्चित् तत्सम्बन्धि व्यापारविशेष अभिधायी ईक्षति धातुः श्रूयते। अत्र ईक्षतेः इत्यत्र ईक्षणं नार्थः। ईक्षणम् अर्थश्चेत् ईक्षितिः इति प्रयोगस्य स्त्रियामुक्तिन् भवति चेत् ईक्षितिः इति स्यात्। तत्र भगवता दीपे ईक्षणात् इति अर्थवर्णनं कृतम्। ईक्षणात् इति लक्षणया स एव अर्थः इति लिखितमस्ति। स्वप्रकाशिकायाम् अत्र किञ्चित् विचारितम्। श्रूयमाणात् ईक्षतेर्धातोः इति श्रूयमाणात् ईक्षतेर्धातोः इति अर्थवर्णनं श्रुतप्रकाशिकायाम् इष्टम्। कोऽर्थः इति चेत् भाष्ये सच्छब्दवाच्यसम्बन्धी यो व्यापारः तद्विशेष अभिधायिनः ईक्षतेर्धातोः श्रवणादित्यस्ति। श्रूयमाणादि ईक्षतेर्धातोः इत्युक्तौ तर्हि एतद्विशेषणं व्यापारविशेष अभिधायिनः इति विशेषणं तत्र अन्वेति इक्स्तिको धातुनिर्देशे इति भवति। अत्र अर्थोपादानं न विवक्षितम्। किमर्थं तत्र भाष्यकारेण ईक्षतेर्धातोः श्रवणादित्युक्तम् चेत् तदैक्षत बहुस्यां प्रजायेय इत्यस्ति किल। तदैक्षत अत्र ईक्षति धातुः तत्र प्रयुक्तः वर्तते श्रुतौ। तत्स्वारस्यम् अत्र प्रतिपादयितुम् तत्स्वारस्यं प्रतिपादयितुम् इच्छति सः। ज्ञायते वा? तत्र ईक्षणादिति अर्थवर्णनं क्रियते चेत् तत्र स्वारस्यं न भवति। ईक्षते धातोः श्रवणादित्युक्तौ तदानीं श्रुतेः तत्र उपादानं भवति। तदैक्षते श्रुतेः तत्र अनुवादः कृतः भवति। तदर्थमेव ईक्षतेर्धातोः श्रवणादिति भाष्यकृता उक्तम्।
तदेक्षरबहुस्यां प्रजायेय इति ईक्षणक्रियायोगश्च अचेतने प्रधानेन सम्भवति। अतः ईदृश ईक्षणक्षमः चेतनविशेषः सर्वज्ञ सर्वशक्तिः पुरुषोत्तमः सच्छब्दाभिधेयः। निगमं तत्र करोति। अशब्दं जगत्कारणवादिवाक्यप्रतिपाद्यं न इति सूत्रार्थः। लभ्यार्थः पुरुषोत्तमः सच्छब्दवाच्यः, पुरुषोत्तमः एव सच्छब्दवाच्यः इति। तथा च सर्वेषु सृष्टिप्रकरणेषु ईक्षापूर्विकैव सृष्टिः प्रतीयते। स ईक्षत लोकान् सृजा इति स ईक्षाञ्चक्रे इत्यादिषु पश्यन्तु। स्वयमेव भाष्यकारः किमर्थम् ईक्षतेर्धातोः श्रवणादि व्याख्यानं कृतवान्? शब्दस्वारस्यं वर्तते। ईक्षणमिति साक्षात् तस्य अर्थः लक्षणेन न वक्तव्यः। तर्हि स्वयं भाष्यकारः कथं तत्र दीपे तथा अवदन्ति चेत् तत् लभ्यार्थः अर्थस्वारस्यं मनसि निधाय तैः तथा कृतम्। यतः अस्माभिः पूर्वमेव उक्तं सदात्मादिशब्दाः येषु प्रकरणेषु सन्ति तत्सर्वं वाक्यजातम् अत्र विचार्यम्। तत्र तु ईक्षाञ्चक्रे सईक्षता इत्यादिकम् अस्ति किल, सर्वं सङ्ग्रहीतुम् ईक्षतेर्धातोः श्रवणादिति कथनं युक्तम्। ननु च कार्यानुगुणेनैव कारणेन भवितव्यम्। तत्र पूर्वपक्षी पृष्टवान् कार्यानुगुणेनैव कारणेन भवितव्यम्। तर्हि कार्यं सत्वरजस्तममयं भवति, कारणमपि तथैव किल भवति। भवता चेतनः एव उच्यते इति चेत् सर्वकार्यानुगुणः सर्वज्ञ सर्वशक्तिः सत्यसङ्कल्पः पुरुषोत्तमः सूक्ष्मचेचित् वस्तु शरीरकः। एवं कार्यानुगुण्यमस्ति। कार्यं किं? स्थूलचेचित् वस्तु शरीरकं, सूक्ष्मचेचित् वस्तु शरीरकं सर्वकार्यानुगुणं भवति। यथा परास्य शक्तिर्विधैव श्रूयते स्वाभाविकी ज्ञानबलक्रिया च यस्सर्वज्ञ सर्वविधि यस्य ज्ञानवयन्तपः यस्याव्यक्तं शरीरं यस्याक्षरं शरीरं यस्य मृत्युशरीरं एष सर्वभूतान्तरात्मा इति। तस्य सर्वशरीरकत्वं शास्त्रे उक्तमस्ति, तस्य सर्वशक्तित्वम् उक्तमस्ति, सर्वज्ञत्वम् उक्तमस्ति। यः सर्वस्यापि प्रतिपादकं वाक्यं गणयति सर्वज्ञः तत्प्रतिपादकं वाक्यं, सर्वशक्तिः इत्यस्ति तत्प्रतिपादकं वाक्यं, सत्यसङ्कल्पः सत्यसङ्कल्पत्वप्रतिपादकं वाक्यं, सत्यसङ्कल्पत्वप्रतिपादकं वाक्यं तु तपः इत्यस्ति। तप आलोचने पुरुषोत्तमः इत्यस्ति किल, तदेतत् न विलक्षणत्वादित्यादिषु प्रतिपादयिष्यते। अत्र सृष्टिवाक्यानि न प्रधानप्रतिपादनयोग्यानि इत्युच्यते। अत्र सृष्टिवाक्यानि प्रधानप्रतिपादनयोग्यानि न भवन्ति इति अयोगविवच्छेदः क्रियते। रविलक्षणत्वादि द्वितीयाध्याये स्मृतिपादे वर्तते। तत्र तावत् भगवतः जगत्कारणत्वे अनुपत्तिर्नास्ति इत्युच्यते। वस्तुविरोधस्तु तत्रैव परिहरिष्यते। वस्तुविरोधः नाम अचेतनस्य सत्वरजस्तमोमयस्य जगतः अयं भगवान् कथं चेतनः कारणम् उपादानं भवितुमर्हति इति वस्तुविरोधः। वस्तुविरोधो नाम अर्थस्वभावविरोधः तत्रैव परिहरिष्यते। विलक्षणयोरपि कार्यकारणभावः सम्भवति तत्र उच्यते। यत्तूक्तं प्रतिज्ञादृष्टान्तयोगात् अनुमानरूपमेव इदम् इति तत्र असत् हेतुरुपादानात्। अनुमाने मुख्यस्ति हेतुः किल, अनुमाने मुख्यः हेतुर्नोक्तः। येनाश्रुतम् इति एकविज्ञाने सर्वविज्ञाने प्रतिपादयिष्यते। सर्वात्मना तदसम्भवं मन्वमानस्य तत्सम्भवमात्रप्रदर्शनाय दृष्टान्त उपादानम् किल। येनाश्रुतं श्रुतं भवति इति प्रतिज्ञा कृता। सर्व एकविज्ञाने सर्वविज्ञान प्रतिज्ञानं प्रतिपादयिष्यतं। तदानीं सः वदति एकविज्ञान सर्वविज्ञान कथं सम्भवति इति कश्चित् मनुते। तद् शङ्का निरासार्थं तत् सम्भवत्येव। यथा सौम्य एकेन इत्यनेन सम्भवस्थलं प्रदर्शितम्। अनुमानदृष्टान्तः एवं नास्ति। ईक्षत्यादिश्रवणादेव हि अनुमानगन्धाभावः अवगतः। ईक्षत्यादिश्रवणादेव तदैक्षत इति श्रवणादेव अनुमानगन्धः गतः। अनुमानगन्धः कीदृश अनुमानगन्धः?
कार्यसदृशमेव कारणं भवति, कार्यसजातीयमेव कारणं भवति, अनुमानगन्धः गतः।